ओम श्री गणेशाय नमः। श्री विष्णु स्तोत्रम्। किं नु नाम सहस्राणि जपते च पुनः पुनः। यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनम्। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमालिं हलायुधं। गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदांगो गरुडध्वजम्। अनन्तं कृष्णगोपालं जपतो नास्ति पातकम्। गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च संध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः। यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनम्। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमालिं हलायुधं। गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदांगो गरुडध्वजम्। अनन्तं कृष्णगोपालं जपतो नास्ति पातकम्। गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च संध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः। यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनम्। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं। पद्मनाभं सहस्राक्षं वनमालिं हलायुधं। गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं। विश्वरूपं वासुदेवं रामं नारायणं हरिं। दामोदरं श्रीधरं च वेदांगो गरुडध्वजम्। अनन्तं कृष्णगोपालं जपतो नास्ति पातकम्। गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्यां एकादश्यां तथैव च संध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते।
किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगो गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगो गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगो गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि
तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन्नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन्नित्यं सर्वपापैः किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं
गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगो गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगो गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगो गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं
वनमालिं हलायुधां गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमां विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधां गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमां विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधां गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमां विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातः काले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधां गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमां
विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि च चक्ष्वकेशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं हृषीकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगौ गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पातकम् गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्याम् एकादश्यां तथैव च सन्ध्याकाले स्मरेन् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपन् नित्यं सर्वपापै प्रमुच्यते।